भीष्मं च जयद्रथं च कर्णं च धान्यानपि जोधवीरान् मया हतास्त्वं च हिमाद्यधीष्टादिध्यस्य जेतासि गणे सपत्नान्। सञ्जयोवाच एतच्छ्रुत्वं वचनं केशवस्य कृताञ्जलिर्वेपमान किरीटी नमस्त्वा भूय इवाह कृष्णं सगतगतं भीतभितः प्रणम्य। उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। तेन नमेरन महात्मन गरीयसे ब्रह्मण व्याधिकरते अनन्तदेवेश जगन्निवास त्वमक्षरं सत सतत परं ज। त्वमादिदेव त्वमस्य विश्वस्य परं निधानं वेदांसि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपम्। ॐ नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। वायोर्जमोऽग्निवरुणो शशाङ्क प्रजापतिस्त्वं प्रपितामहः नमो नमस्ते स्वसहस्रपुत्र पुनः भूयो नमो नमस्ते। वासुदेवाय स्वाहा। पुरस्तादपृष्ठसासरपुष्टतस्ति नमस्तुति सर्वतैव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। प्रसवं यथोक्तं हे कृष्ण हे जातव हे सखेति अजानतामहिमानं तवेदं मया प्रमादात् प्रणयेन वापि। यावहासार्थमसत्कृतोऽसि विहारसज्जासनं भोजनेषु एकोऽथवाप्यचित तत्समख्यं तदमख्यामयि त्वामहमप्रमेयम्। ॐ पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरोर्गरीयान् न त्वत्समोऽस्त्यभिधको कृतोऽन्यो लोकोत्रयेभ्यः प्रतिमप्रभाव।